अथ 83तमः सर्गः। राघवश्चापि विपुलम् तम् राक्षसवनौकसा श्रुत्वा सङ्ग्रामनिर्घोषम् जाम्बवन्तमुवाचः। सौम्य नूनम् हनुमता कृतम् कर्म सुदुष्करम् श्रूयते च यथा भीमः सुमहानायुधस्वनः। तद्गच्छ कुरु साहाय्यम् स्वबलेनाभिसंवृतः। क्षिप्रमृक्षपते तस्य कपिश्रेष्ठस्य युध्यतः। वृक्षराजस्तथेत्युक्त्वा स्वेनानीकेन संवृतः। आगच्छत्पश्चिमम् द्वारम् हनूमान्यत्र वानरः। अथायाम् तम् हनूमन्तम् ददर्शर्क्षपतिस्तदा। वानरैः कृतसङ्ग्रामैः श्वसद्भिरभिसंवृतम् दृष्ट्वा पथि हनूमांश्च ददृक्षबलमुद्यतम्। नीलमेघनिभम् भीमम् सन्निवार्यन्यवर्तत। स तेन सह सैन्येन सन्निकर्षम् महायशाः। शीघ्रमागम्य रामाय दुःखितो वाक्यमब्रवीत्। समरे युध्यमानानामस्माकम् प्रेक्षताम् च सः। जघानरुदतीम् सीतामिन्द्रजिद्रावणात्मजः। उद्भ्रान्तचित्तस्तान् दृष्ट्वा विषण्णोऽहमरिन्दमा। तदहम् भवतो वृत्तम् विज्ञापयितुमागतः। तस्य तद्वचनम् श्रुत्वा राघवः शोकमूर्च्छितः। निपपात तदा भूमौ छिन्नमूल इव द्रुमः। तम् भूमौ देवसङ्काशम् पतितम् दृश्य राघवम्। अभिपेतुः समुत्पत्य सर्वतः कपिसप्तमाः। आसिञ्चन् सलिलैश्चैनम् पद्मोत्पलसुगन्धिभिः। प्रदहन्तमसंहार्यम् सहसाग्निमिवोत्थितम्। तम् लक्ष्मणोऽथ बाहुभ्याम् परिष्वज्य सुदुःखितः। उवाच राममस्वस्थम् वाक्यम् हेत्वर्थसंयुतम्। शुभे वर्त्मनि तिष्ठन्तम् त्वामार्य विजितेन्द्रियम्। अनर्थेभ्यो न शक्नोति त्रातुम् धर्मो निरर्थकः। भूतानाम् स्थावराणाम् च जङ्गमानाम् च दर्शनम्। यथास्ति न तथा धर्मस्तेन नास्तीति मे मतिः। यथैव स्थावरम् व्यक्तम् जङ्गमम् च तथाविधम्। नायमर्थस्तथा युक्तस्त्वद्विधो न विपद्यते। यद्यधर्मो भवेद्भूतो रावणो नरकम् व्रजेत्। भवांश्च धर्मसंयुक्तो नैव व्यसनमाप्नुयात्। तस्य च व्यसनाभावाद्व्यसनम् चागते त्वयि। धर्मो भवत्यधर्मश्च परस्परविरोधिनौ। धर्मेणोपलभेद्धर्ममधर्मम् चाप्यधर्मतः। यद्यधर्मेण युज्येयुर्येष्वधर्मः प्रतिष्ठितः। न धर्मेण वियुज्येरन्नाधर्मरुचयो जनाः। धर्मेणाचरताम् तेषाम् तथा धर्मफलम् भवेत्। यस्मादर्था विवर्धन्ते येष्वधर्मः प्रतिष्ठितः। क्लिश्यन्ते धर्मशीलाश्च तस्मादेतौ निरर्थकौ। बध्यन्ते पापकर्माणो यद्यधर्मेण राघव। वधकर्म हतो धर्मः सहतः कम् वधिष्यति। अथवा विहितेनायम् हन्यते हन्ति चापरम्। विधिः सलिप्यते तेन न स पापेन कर्मणा। अदृष्टप्रतिकारेण अव्यक्तेनासता सता। कथम् शक्यम् परम् प्राप्तुम् धर्मेणारिविकर्षण। यदि सत् स्यात् सताम् मुख्य नासत् स्यात् तव किञ्चन। त्वया यदीदृशम् प्राप्तम् तस्मात् तन्नोपपद्यते। अथवा दुर्बलः क्लीबो बलम् धर्मोऽनुवर्तते। दुर्बलो हृतमर्यादो न सेव्य इति मे मतिः। बलस्य यदि चेद्धर्मो गुणभूतः पराक्रमैः। धर्ममुत्सृज्य वर्तस्व यथा धर्मे तथा बले। अथ चेत् सत्यवचनम् धर्मः किल परन्तप। अनृतम् त्वय्यकरणे किम् न बद्धस्त्वया विना। यदि धर्मो भवेद्भूत अधर्मो वा परन्तप। न स्म हत्वा मुनिम् वज्रीकुर्यादिज्याम् शतक्रतुः। अधर्मसंश्रितो धर्मो विनाशयति राघव। सर्वमेतद्यथा कामम् काकुत्स्थ कुरुते नरः। मम चेदम् मतम् तात धर्मोऽयमिति राघव। धर्ममूलम् त्वया छिन्नम् राज्यमुत्सृजता तदा। अर्थेभ्योऽथ प्रवृद्धेभ्यः संवृत्तेभ्यस्ततस्ततः
क्रियाः सर्वाः प्रवर्तन्ते पर्वतेभ्य इवापगाः अर्थेन हि विमुक्तस्य पुरुषस्याल्पचेतसः विच्छिद्यन्ते क्रियाः सर्वा ग्रीष्मे कुसरितो यथा सोऽयमर्थम् परित्यज्य सुखकामः सुखैधितः पापमाचरते कर्तुम् तदा दोषः प्रवर्तते यस्यार्थास्तस्य मित्राणि यस्यार्थास्तस्य बान्धवाः यस्यार्थाः स पुमान् लोके यस्यार्थाः स च पण्डितः यस्यार्थाः स च विक्रान्तो यस्यार्थाः स च बुद्धिमान् यस्यार्थाः स महाभागो यस्यार्थाः स गुणाधिकः अर्थस्यैते परित्यागे दोषाः प्रव्याहृता मया राज्यमुत्सृजता धीर येन बुद्धिस्त्वया कृता यस्यार्था धर्मकामार्थास्तस्य सर्वम् प्रदक्षिणम् अधनेनार्थकामेन नार्थः शक्यो विचिन्वता हर्षः कामश्च दर्पश्च धर्मः क्रोधः शमोदमः अर्थादेतानि सर्वाणि प्रवर्तन्ते नराधिपा येषाम् नश्यत्ययम् लोकश्चरताम् धर्मचारिणाम् तेऽर्थास्त्वयि न दृश्यन्ते दुर्दिनेषु यथाग्रहाः त्वयि प्रव्रजिते वीरगुरोश्च वचने स्थिते रक्षसापहृता भार्या प्राणैः प्रियतरा तव तदद्य विपुलम् वीरदुःखमिन्द्रजिता कृतम् कर्मणा व्यपनेष्यामि तस्मादुत्तिष्ठ राघव उत्तिष्ठ नरशार्दूल दीर्घबाहो धृतव्रता किमात्मानम् महात्मानमात्मानम् नावबुध्यसे अयमनघतवोदितः प्रियार्थम् जनकसुता निधनम् निरीक्ष्य रुष्टः सरथगजहयाम् स राक्षसेन्द्राम् भृशमिषुभिर्विनिपातयामि लङ्काम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 83तमः सर्गः।